महशिवाय ॐ उमामहेश्वराय नमः अथ हरितालिका व्रतकथा ॐ मन्दारमाला कुलितालकाय्य कपालमाला देव ्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय कैलासशिखरे रम्ये गौरी पृच्छति शङ्करं कु्याद्गुह्यतरं गुह्यं कथयस्व महेश्वर सर्वेषां सर्वधर्माणाम् अल्पायाशम् महत्फलम् प्रसन्नोषि मया नाथ तदर्थम् ब्रूहि ममाकृतः केन त्वम् हि मया प्राप्तस्तपोदानव्रतादिना अनादिमद्य निदनो भरता चैव जगत्प्रभुः ईश्वर उवाच शृणु देवी प्रवक्ष्यामि तवाग्रैव्रतमहुतमम् यद् कोप्यं मम सर्वस्वम् कथयामि तव प्रिये यथा चोडुगणे चन्द्रो ग्रहाणां भानुरेव च वर्णानां च यथा विप्रो देवानां विष्णुरेव च नदीनां च यथा गङ्गा पुराणाम् च भारतं वेदानां च यथा श्याम इन्द्रियाणां मनो यथा पुराणाम् यथोदितम् एकाग्रेण शृणुष्वृष्टं व्रतं येन व्रतप्रभावेण प्रातमर्धाशनं मम तत् सर्वं कथयिष्येहं त्वं मम प्रेयसी यतः भाद्रे माशिषिते पक्षे तृतीया हस्तसंयुते तदनुष्ठानमात्रेण सर्वपापात् प्रमुच्यते शृणु देवी त्वया पूर्वं यद्व्रतं चरितं मम तत्सर्वं सर्वं कथयिष्यामि यथावृत्तं हिमालये पार्वत्युवाच कथं कृतं मया नाथ व्रतानामुत्तमं व्रतं तत्सर्वं सर्वं श्रोतुमिच्छामि शाण्महेश्वर शिव उवाच अस्ति तत्र महादिव्यो हिमवान् वैनगेश्वरः नानाभूमि समाकीर्णो नानापक्षिसमायुक्तो नाना नानामृगविचित्रितः यत्र देवाः स्वगन्धर्वाः सिद्धचारणगुय्यकाः विचरन्ति सदा हृष्टा गंधर्वागत तत्परा स्फाटिकंचन सींग मनी वै दुर्यपोषितुजैरलिख निवाकाशम यथा इमेन यहां पूरीत गंगाध्वनि विनोदीता पावती या पाल्य पचरती तपा अब्धवादशकी धूम्रपाण मधोमुखी संवत्सर चत पक्वर्नाशनम जले मग्ना वैशाखे चाग्निशे श्रावणे च बहिर्वासा अन्नपानविवर्जिता दृष्ट्वा ता तत्कष्टं चिन्तया दुःखितो भवत् कस्मै देया मया कन्या एवं चिन्तातुरोऽभवत् तैदावावसरे प्राप्तो ब्रह्मपुत्रस्तु धर्मविद् नारदो मुनिशार्दूल शैलपुत्री दिदृच्छया ददत्वाऽर्घ्यविष्टरं पाद्यम् नारदं प्रोक्तवान् गिरिः हिमवान् उवाच किमर्थमागतः स्वामिन् वदस्वमुनिषत्तमो महाभागेन सम्प्राप्तः त्वद्गामनमुत्तमं नारद उवाच शृणुत् विष्णुना प्रेषितोऽस्म्यहम् योग्यं योग्याय योग्या दातव्यं त्वया वासुदेवशमो नास्ति ब्रह्मसकृशिवादिषु तस्माद्देया त्वया कन्या अत्रार्थे शं मम हिमवानुवाच वासुदेवः स्वयं देव कन्यां प्रार्थयते यदि तदा मया प्रदातव्या त्वदागमनगौरवात् इत्येवं कथितं श्रुत्वा नभस्यन्तरदधे मुनि ययौ पीताम्बरधरं शङ्खचक्रगताधरं नारद उवाच कृताञ्जलिपुटो भूत्वा मुनीन्द्रस्तं भाषत शृणु देव भवत्कार्यं विवाहो निश्चितस्तव हिमवांस्तु ततो उवाच वचनं मुदा ददतासि त्वं मया पुत्री देवाय गरुडध्वजे श्रुत्वा वाक्यं पितुर्देवी गता च शखिमन्दिरं भूमौ पतित्वा त्वं तत्र विललापाति दुःखिता शक्युवाच विलपनति तदा दृष्ट्वा सखी वचनम् अब्रवी किमर्थं दुःखिता देवी कथयस्व ममाकृतः यद्भवत्याभिलषितं करिष्येहं न संशयः पार्वत्युवाच सखी शृणु मम प्रीत्या मनोभिलषितं मम महादेवं च भर्तारं करिष्येऽहं न संशयः एतन्मे चिन्तितं कार्यं तेः कृतमन्यथा तस्मात् तस्माद्देहपरित्यागं करिष्येऽहं न संशयः पार्वत्या वचनं श्रुत्वा सखीवचनमब्रवी स सख्योवाच पिता यत्र न जानाति गमिष्यामि हि तद्वनम् इत्येवं सम्मतं कृत्वा नीतासि त्वं महद्वनं पिता निरीक्षयामासहिमवांस्तु गृहे गृहे केन नीतास्ति मे पुत्री देवदानव किन्नराः नारदाग्रे कृते सत्यं दास्ये च गरुडध्वजे इत्येवं चिन्तया विष्टो मूर्छितोऽपि गतापहा कृत्वा प्रधावन्तो लोकास्ते गिरिपुङ्गवम् उचूर्गिरिवरं सर्वे मूर्च्छाहेतुं गिरे गिरेवद दुःखश्च हेतुं हे शृणुत कन्यारत्नमृतं मम दंष्टा वा कालसर्पेण सिंहव्याघ्रेण वाहता न जाने क्व गता पुत्री केन दुष्टेन वाहिता चौखमुपेशोकसन्तप्तो वा तेनेव महातरु गिरिर्वर्णात्मनं तातस् त्वदालोकनकारणात् सिंहव्याघ्रैश्च भल्लैश्च रोहिभिश्च महावनम् त्वं चापि विपिने घोरे व्रजन्ति शकिभिः सह तत्र दृष्ट्वा नदी रम्यां तततीरे च महाकुमां तां प्रविश्य शखी शार्धमनुनभोगविवर्जिता संस्थाप्य बालुकालिङ्गम् पार्वत्या सहितं मम भाद्र शुक्ल तृतीयायां त्वमरचन्ते तु हस्तभे तत्र वाद्येन गीतेनो व्रतराज प्रभावेनो आसनं चलितं मम संप्राप्तो हम तदा तत्र यत्र त्वम पार्वत्य उवाच प्रसन्नोऽस्मि मया प्रोक्तं वरं वरानने यदि देव प्रसन्नोषि भर्ता भव महेश्वर तथेति युक्त्वा तु सम्प्राप्त कैलासः पुनरेव च ततः प्रभाते प्रतिमां नद्यां कृत्वा विसर्जनं पारणं तु कृतं तत्र सख्या सह त्वया शुभे हिमवानपितं देशं मा जगामघनं वणनं चतुरासां निरीक्षस्तु विकलः पतितो भुवे दृष्ट्वा तत्र नदीतीरे प्रषुप्तं कन्यकाद्वयम् उत्थाप्योत्सङ्गमारोप्य रोदनं कृतवान् गिरे सिंहव्याघ्रादिभिर्युक्तं किमर्थं वनमागता पार्वत्युवाच शृणुतातमया तथा तु शङ्करे तदन्यथा कृतं तात तेनाहं वनमागता तथेति युक्त्वा तु हिमवान् नीतासि त्वं गृहं प्रति यथा प्रयुक्तमस्माकं कृत्वा वैवाहिकीं क्रियां तेन व्रतप्रभावेण प्राप्तमर्धाशनं क्रिये तदादिव्रतराजस्तु कस्याग्रेष्ण्यवेदयन् व्रतराजस्य नामेदं शृणु देवी यथा भवेत् अलिर्भिर्हरिता यस्मात् तस्मात् सा हरितालिका पार्वत्युवाच नामेदं कथितं नाथ विधिं वद मम प्रभो किं पुण्यं किं फलं चाश्च केन वा क्रियते व्रतम् ईश्वरुवाच शृणु देवी विधिं वक्षे नराणाम्रतमुत्तमं कर्तव्यं तु प्रयत्नेन यदि सौभाग्यमिच्छति तोरणादिप्रकर्तव्यं कदलीस्तम्भमण्डितम् आच्छाद्यपटवस्त्रेण नानावर्णविचित्रितम् चन्दनादि सुगन्धेन लेपयेत् गृहमण्डपम् शंख भेरी में बहु नाना मंगल नानामसंचारे कर्तव्य मम ष्मी स्प्रतिमा त्र पार्वत्याशयिता मम पूजे बहु नाना पुष्पैर्गंधूपैर्मनोह नाकार नैवेद्यूपोश्य जागरणी नारीकेले हैं पुंग फले जंबीरे रह सलवंग के है बीज पूरा है इस तुनारंगे हैं अलहेर्न्येर विशेषता ऋतुदेशो दुभवे इस्चैवो अलहे इस्चो कुशुमेर भी धूप अधी पाद न पूजायेत शिवाय ये शिवरूपिन्ये मंगलाये महीस्वरी शिवे शर्वार्थदेवि शिवरूपेण स्तु ते शिवरूपे नमस्तुभ्यं शिवाय्ये सततं नमः नमस्ते ब्रह्मरूपिणी जगद्धात्रे नमो नमः संसारभयसंत्रस्तत्राहि मां शृङ्गवाहिनी येन कामेन भो देवि पूजितासि महेश्वरी राज सौभाग्य में देहि प्रसन्ना भव पार्वती मंत्रे नानेन भो देवी पूजये दुमया सह कथा दत्याद्वस्त्रादिकं तथा ब्राह्मणाय प्रदातव्यं वस्त्रधेनु हिण्यक कृद्वैवं चैकचित्तेन दंपतिभ्यां सहैवतु संकल्पस्तु तत कुत् वस्त्र रनाकम चं कुरुते देवी शर्व है प्रमुच्य सप्तजन्म भवेद्राज्यम सौभाग्यसुखदायकम तृतीयां तो या नारी अन्नाहारम सामचरे सप्तजन्म बन्ध्या बंद च पुनः पुनः दारिद्र्य दुःखभागिनी शापति नरके घोरे नोपवासम करोतिया अन्नाहारा शुक्री श्यात मर्की जलौका जलपान क्षीराहारेण सर्णी महारा भवे व्याघ्री मार्जारी दधि भक्षण मिष्ठात्रात पिपीलिका जन्म मक्षिका सर्व भक्षण निद्रावसे ना जगरी कुकुटी पति वंचना तस्मात् सर्व प्रयत्नेन व्रतं कुर्यु सदा स्त्रियः कांचनं राजतं ताम्रं यथावशस्य भाजनम् दापयेतन्नम् विप्राय पारणं तदनन्तरम् एवं विधिं या कुरुते च नारी मया निभंसा लभते च स्वामिनम् विनाशकाले तव तुल्यरूपं सायुज्य भुक्तिं लभते च मुक्तिम् अश्वमेधसहस्राणि वाजपेयसतानि च कथाश्रवणमात्रेण ततः फलम् प्राप्यते नर एतत् ते कथितं देवी व्रतानां व्रतमुत्तमम् यत्कृत्वा सर्वपापेभ्यो मुच्यते नात्र संशयः सम्पूर्णम्